विरह गुरुना स्वाधिकारात् प्रमत्थ शापेनास्तिङ्गमिदमहिमा वर्षभागेण भर्तुः कश्चित् कान्दा विरह गुरुना स्वाधिकारात् प्रमत्थ शापेनास्तिङ्गमिदमहिमा वर्षभागेण भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निगच्छाया तरुषु वसिदं रामगिर्याश्रमेषु तस्मिन्नद्रौ कदिचिद्बला विप्रयुक्तः स कामी नीत्वा मासान् कनकवलय भ्रंशरिष्ट प्रघोष्ट कश्चित् कान्दा विरह गुरुना स्वाधिकारात् प्रमत्थ शापेनास्तिङ्गमिदमहिमा वर्षभागेण भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निगच्छाया तरुषु वसिदं रामगिर्याश्रमेषु तस्मिन्नद्रौ कदिचिद्बला विप्रयुक्तः स कामी नीत्वा मासान् कनकवलय भ्रंशरिष्ट प्रघोष्ट आषाढस्य प्रथमदिवसे मेघमाश्लिष्टसानुं प्रेक्षणीयं ददर्श तस्य स्थित्वा कथमपि पुरः कौतुकादानहेतो अन्धर्वश्पश्चिरमनुजरो राजराजस्य ददैवो मेघालोके भवति सुखिनो मेघमाश्लिष्टसानुं खण्डाश्लोके प्रणयिनी जने किं पुनर्दूरसंस्थे मेघालोके भवति सुखिनो पेन्यदावृत्ति चेद खण्डाश्लोके प्रणयिनी जने किं पुनर्दूरसंस्थे। धन्यवादः।